अस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। सर्वेभ्यः नमो नमः। अद्य संस्कृतसम्भाषणवर्गस्य त्रयोदशः दिवसः अस्ति। द्वादशः दिवसः वयम् अस्तु द्वादशः वा त्रयोदशः, इतः परं दिवसं न वदामि। अस्तु, यावत् वयं प्रथमा विभक्ति, द्वितीया विभक्ति, तृतीया, चतुर्थी, पंचमी, षष्ठी एताः विभक्तिः दृष्टाः, अस्माभिः दृष्टा, वयं दृष्टवन्तः। प्रथमा विभक्ति कर्ता रामः गच्छति, द्वितीया विभक्ति रामः अयोध्यां गच्छति, तृतीया विभक्ति रामः लक्ष्मणेन सह अयोध्यां गच्छति, रामः सीतायै अयोध्यां गच्छति, रामः लङ्कायाः लक्ष्मणेन सह अयोध्यां गच्छति, दशरथस्य रामः लङ्कायाः अयोध्यां लक्ष्मणेन सह गच्छति। सर्वाः विभक्तयः एकस्मिन् वाक्ये। रामः गच्छति कर्ता, रामः अयोध्यां गच्छति कर्म, रामः लक्ष्मणेन सह गच्छति करण, रामः सीतायै गच्छति संप्रदान, चतुर्थी विभक्ति सीतेसाठी, रामः लंकायाः अयोध्यां गच्छति पंचमी, लंकेतून अयोध्येत जातो, दशरथस्य रामः लंकायाः अयोध्यां सीतायै लक्ष्मणेन सह गच्छति। अवगच्छन्ति चेत् उत्तमं, नो चेत् नास्ति चिन्ता। षड्विभक्तीनां वाक्यानि अस्माभिः करणीयानि। कर्ता, कर्म, करण, संप्रदान, अपादान, संबंध। अस्तु, एतावत् वयं दृष्टवन्तः। अद्य सप्तमी विभक्तिं पश्यामः। सप्तमी विभक्तेः कः अर्थः, सप्तमी विभक्तेः कथं प्रयोगं कुर्मः, एतत् सर्वम् अद्य पश्यामः। तत्पूर्वं ह्यः एकं गीतं भवन्तः श्रुतवन्तः, भवन्तः गीतवन्तः। अद्य तद्गीतं पूर्णं कुर्मः, अनन्तरम् अग्रे सप्तमी विभक्तिं पश्यामः। तावत् तत्पूर्वं गीतद्वयं गायामि। सन्ततं पाहि मां सङ्गीतश्यामले, सर्वाधारे जननि रे सर्वाधारे, जननी चिन्तितार्थप्रदे चिद्रूपिणी शिवे, श्रीगुरुगुहसेविते शिवमोहाकारे, सन्ततं पाहि मां सङ्गीतश्यामले, सर्वाधारे जननि रे सर्वाधारे, सामगानप्रिये कामकोटिनीलये, शङ्करी सुन्दरी सारतरलहरी, चण्डिके निर्मले कामिनी मोदिनी, पाहि गुरुगुह जननी,
पाहि गुरुगुह जननी सामगान प्रिये कामकोटि निलये शंकरी सुंदरी सुन्दरी सारतर लहरी पङ्क्तिद्वयं वयं दृष्टवन्तः एकवारं गायामि अनन्तरं बालाराम दादा महोदय मम पश्चात् अनुगायति गुरुगुह सरसिज करपद शुभकर मूर्ते सुरवर शिव सुत भुवनपते एकवारं पुनः शृण्वन्तु गुरुकुह सरसिज करपद शुभकर मूर्ते सुरवर शिव सुत भुवनपते बालाराम महोदय मम पश्चात् अनुगायतु गुरु गुह सरसिज कर पद शुभ कर मूर्ते सुरवर शिव सुत भुवनपते मम पश्चात् अनुगायतु मुरहर हरिहय मुरहर हरिहय विधिनुत विधिनुत बहुविध कीर्ते बहुविधि एक मिनिट सर बहुविध कीर्ते बहुविध कीर्ते मुरहर हरिहय विधिनुत बहुविध कीर्ते मुरहर हरिहय विधिनुत बहुविध कीर्ते चुकलं थांबा माझं पण सर मुरहर हरिहय विधिनुत बहुविध कीर्ते मुरहर हरिहय विधिनुत बहुविध कीर्ते नरपति नत मुनि नरपति नाथ मुनि युत सुमते युत सुमते एकवारं सर्वे शृण्वन्तु अनुगायतु मुरहर हरिहय विधिनुत बहुविध कीर्ते नरपति नत मुनि युत सुमते गुरु गुह सरसिज करपद शुभकर मूर्ते सुरवर शिव सुत भुवनपते मुरहर हरिहय विधिनुत बहुविध कीर्ते नरपति नत मुनि युत सुमते गुरु गुह सरसिज कर पद शुभ कर मूर्ते सुरवर शिव सुत भुवनपते मुरहर हरिहय विधिनुत बहुविध कीर्ते नरपति नत मुनि युत सुमते एतावत् सर्वे शृण्वन्तु अभ्यासं कुर्वन्तु तदा एव आगच्छति अन्यथा एकस्मिन् पाठे न आगच्छति निरुपम जयकर निरतिशय सुखद सरस सततमवस्थिरतर शक्ति निरुपम जयकर निरतिशय सुखद सरस सततमवस्थिरतर शक्ति एषा पङ्क्तिद्वयं श्वः पश्यामः गुरु गुह सरसिज कर पद शुभकर मूर्ते सुरवर शिव सुत
भुवनपते मुरहर हरिहय विधिनुत बहुविध कीर्ते नरपति नत मुनि युत सुमते निरुपम जय कर निरतिशय सुखद सरस सततमवस्थिरतर शक्ति निरुपम जय कर निरतिशय सुखद सरस सततमवस्थिरतर शक्ति गुरु गुह सर सीज कर पद शुभ कर मूर्ति अद्य सप्तमी विभक्ति ताम सप्तमी विभक्तिं पश्यामः। रामः रामे रामः रामे पुस्तक वदन्तु पुस्तके विद्यालय विद्यालये मार्ग मार्गे मार्गे गृह गृहे गृहे हस्त हस्ते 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 वृक्षः वृक्षे वृक्षे तडागः तडागे नगरं नगरे नगरे उद्यानम् उद्याने उद्यायने उद्याने कार्यालयम् कार्यालये कार्यालये रामः रामे अर्थः अस्ति रामामध्ये किंवा रामावर आत किंवा वर यदा उदाहरणानि पश्यामः तदा इतोपि स्पष्टं भविष्यति अधिकं स्पष्टं भविष्यति रामः रामे एतत् अस्माभिः स्मरणीयं रामः रामे पुस्तकं पुस्तके बालकः बालके गृहं गृहे यत्र अकारान्त शब्दः अस्ति राम तत्र रामे एकार भविष्यति अकारस्य स्थाने एकारः भविष्यति सप्तमी विभक्तौ अग्रे पश्यामः वनं वने नगरं धनं धने धने पुष्पं पुष्पे पुष्पे फलं फले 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 चित्ते चित्ते राज्यं राज्ये देशं देशे देशे विदेशं विदेशे विदेशे पत्रं पत्रे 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 वनं नपुंसकलिङ्गं शब्दः भवति तत्र अपि वने पुल्लिङ्गः नपुंसकलिङ्गः समानम् एव तृतीया विभक्तेः पश्चात् वनम् इति नपुंसकलिङ्गं शब्दः रामवत् एव चलति नपुंसकलिङ्गं शब्दः रामवत् एव चलति वनं वने अग्रे पश्यतु सीता सीतायां सीता सीतायां नौका नौकायां पाठशाला पाठशालायां नासिका नासिकायां नासिकायाम् उत्पीठिका उत्पीठिकायां पीठिकायाम् एतावत् सर्वे शब्दाः आकारान्त शब्द पत्रपेटिका पत्रपेटिकायां दूरभाषा दूरभाषायां दूरभाषायां बालिका बालिकायां लता लतायां माला मालायां मालायां पाठशाला पाठशालायां पाकशाला पाकशालायां यज्ञशाला यज्ञशालायां अध्यापिका अध्यापिकायां कथा कथायां
कथायां वृद्धा वृद्धायां वृद्धायां अजा अजायां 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 रामः रामे वनं वने सीता सीतायां नदी नदी नद्यां नदी नद्यां देवी देव्यां देव्यां जननी जनन्यां पृथ्वी पृथिव्यां पृथ्व्यां नदी गौरी गौर्यां गौर्या गौर्यां पांचाली पांचाल्यां शाल्यां पांचाल्यां सोनाली सोनाल्यां भवानी भवान्यां भवान्यां रामः रामे वनं वने सीता सीतायां नदी नद्याम् इदानीं पश्यन्तु कथं प्रयोगं कुर्मः। सप्तमी विभक्ति पुस्तकं हस्तः पुस्तकं हस्ते अस्ति पुस्तकं हस्तः हस्ते अस्ति स्क्रीन दिसते हो आम् आम् द्रष्टुं शक्यते हस्तः हस्ते जलं जलं चषकः जलं शृण्वन्तु शृण्वन्तु जलं चषकः जलं चषके अस्ति जलं चषके अस्ति गृहे किं किम् अस्ति इदानीं शृण्वन्तु शृण्वन्तु गृहे गृहे दूरदर्शनम् अस्ति दूरदर्शनं गृहे सङ्गणकः अस्ति पश्यन्तु सङ्गणकः अस्ति गृहे उत्पीठिका अस्ति गृहे उत्पीठिका अस्ति गृहे दूरदर्शनम् अस्ति गृहे उत्पीठिका अस्ति गृहे सङ्गणकः अस्ति गृहे पुस्तकानि सन्ति गृहे पुस्तकानि सन्ति गृहे आसन्दः अस्ति गृहे आसन्दः अस्ति गृहे व्यजनम् अस्ति गृहे व्यजनम् अस्ति गृहे गोलदीपकः गोलदीपकः ट्यूबलाइट दंडदीपकः दंडदीपकः बल्ब गोलदीपकः गृहे घरामध्ये गृहे घरात् गृहे दूरदर्शनम् अस्ति गृहे सङ्गणकः अस्ति गृहे उत्पीठिका अस्ति गृहे पुस्तकानि सन्ति गृहे आसन्दः अस्ति गृहे व्यजनम् अस्ति गृहे गोलदीपः अस्ति गोलदीपकः अस्ति भवतः गृहे एकमेकं सरलं सरलं वाक्यं सोफा इत्युक्ते किं सरलं सरलं वाक्यं वदन्तु एकमेकं वाक्यं गृहे किं किम् अस्ति मम गृहे डैश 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 अस्ति क्रमः अंजलि भगिनी धनश्री भगिनी मंगल भगिनी बीना भगिनी किरण भगिनी संतोष बालाराम दादा संतोष हाँ शीघ्रं शीघ्रम् एकमेकं वाक्यं किं किम् अस्ति भवत्याः गृहे भवतः गृहे मम गृहे घटी अस्ति मम गृहे घटी अस्ति हाँ अग्रे मम गृहे दण्डदीपकः अस्ति मम गृहे दण्डदीपकः अस्ति
अग्रे मम गृहे सङ्गणकः अस्ति। मम गृहे सङ्गणकः अस्ति सङ्गणकं त्यक्त्वा इतोपि कः अस्ति किम् अस्ति सङ्गणकः अहमेव उक्तवान् अग्रे मम गृहे मम माता गृहे अस्ति। मम गृहे बीना भगिनी मम गृहे माता अस्ति। मम गृहे माता अस्ति माता पितरौ स्तः उत्तमं हा किरण भगिनी मम गृहे शीतकम् अस्ति। मम गृहे शीतकम् अस्ति शीतके किं किम् अस्ति अनन्तरं लिखन्तु शीतके किं किम् अस्ति शीतके फलानि शाकानि जलं जम्बीरफलानि बहूनि फलानि सन्ति शाकानि सन्ति तेषां नामानि गूगल करोतु अस्तु अग्रे बालानंद दादा मम गृहे पुस्तकानि सन्ति पुस्तकानि सन्ति इतोपि कः अस्ति किम् अस्ति पुस्तकानि सन्ति हा पुस्तकानि अहमेव उक्तवान् अजून काय आहे पुस्तक सोडून मम गृहे दूरदर्शनम् अस्ति दूरदर्शनम् अस्ति मम गृहे एकमेव वाक्यम् अलम् एकं वाक्यम् एकेन वाक्येन अलम् संतोष महोदय मम गृहे व्यञ्जनम् अस्ति। व्यञ्जनं न व्यजनं व्यञ्जनम् अस्ति। व्यञ्जनम् इत्युक्ते जानन्ति अस्तु वृक्षः वृक्षे इत्युक्ते किम् पोपट शुकः वृक्षे शुकः अस्ति अग्रिमं वाक्यं अंजलि भगिनी वृक्षे मर्कटः अस्ति वानरः अस्ति कपिः अस्ति हरिः अस्ति हरिः एकः अन्यः अर्थः भवति वानरः अस्ति वृक्षे नीडम् वृक्षे नीडम् अस्ति हा घरट्यात पक्षी कसं बोलणार अस्तु वदतु नीडे पक्षी न पक्षी अस्ति। सरलः शब्दः अस्ति खगः नीडे खगः अस्ति वानरस्य मुखे किम् अस्ति वानरस्य मुखे फलम् अस्ति। कदलीफलम् अस्ति। कदलीफलं न पत्रं दृश्यते मया अस्तु अग्रिम हा वृक्षे मंगल भगिनी वृक्षे पत्रम् अस्ति। एकमेव पत्रं पत्राणि सन्ति उत्तमं फलानि सन्ति चतुर्थे चित्रे फलानि सन्ति अस्तु वृक्षे शुकः अस्ति वृक्षे वानरः कपिः अस्ति वृक्षे नीडम् अस्ति नीडे खगः अस्ति वृक्षे फलानि सन्ति उत्तमम् अस्तु पश्यतु अत्र ग्रामः इत्युक्ते सर्वे जानन्ति विद्यालयः सर्वे जानन्ति प्रकोष्ठः इत्युक्ते रूम छोटा घर प्रकोष्ठः आसन्दः सर्वे जानन्ति
शिक्षकः सर्वे जानन्ति, विश्वासः अपि सर्वे जानन्ति। सर्वान् शब्दान् सर्वे जानन्ति। अस्तु, इदानीं पश्यतु, ग्रामे विद्यालयः अस्ति। ग्रामे विद्यालयः अस्ति। अग्रे वदतु कः अस्ति इदानीं? बीना भगिनी, डैश वर्गः अस्ति। विद्यालये, प्रकोष्ठे, आसन्दे, शिक्षके, विश्वासे। वदतु बीना भगिनी एव। डैश वर्गः अस्ति। बीना भगिनी अस्ति वा न? सर म्यूट होता माइक। सर मम ग्रामे मम ग्रामे वर्गः अस्ति। न न न न, पश्यतु, अत्र पर्यायानि दत्तानि, अत्र विकल्पाः दत्ताः, तेषु ग्रामः अभवत्। इदानीम् अत्र कः विकल्पः आगच्छति? कः विकल्पः अत्र भवितुम् अर्हति? प्रकोष्ठ, विद्यालय, कळले का नाही? सर मला नाही समजलं। हे बघा 6 ऑप्शन दिलेले आहेत। हो, काढलेल्या जागा भरा. विद्यालय कुठे असणार? विद्यालय गावात। म्हणून ग्रामे। वर्गः अस्ति, वर्गः कुत्र अस्ति? विद्यालय. विद्यालय। विद्यालय। इदानीम् अवगतवन्तः? आम्. विद्यालये वर्गः अस्ति। उत्तमम्। अग्रे पश्यतु, अत्र किरण महोदय। डैश आसन्दः अस्ति। प्रकोष्ठे आसन्दः अस्ति। हा, रूम मध्ये खुर्ची आहे। अग्रे डैश शिक्षकः अस्ति। हा, बालराम दादा, डैश शिक्षकः अस्ति। आसन्दे शिक्षकः अस्ति आम, किंवा विद्यालये शिक्षकः अस्ति असं पण होऊ शकतं सर. असं पण होऊ शकतं, पण विद्यालय आधीच झालंय ना. हा, आसन्दे शिक्षकः अस्ति. आसन्दे शिक्षकः अस्ति। डैश विश्वासः अस्ति। संतोष दादा। शिक्षकः विश्वासः अस्ति। न, दोषः भवति अत्र। शुद्धं वाक्यं वदतु। शिक्षके विश्वासः अस्ति। शिक्षके विश्वासः अस्ति। ग्रामे विद्यालयः अस्ति। विद्यालये वर्गः अस्ति। प्रकोष्ठे आसन्दः अस्ति। आसन्दे शिक्षकः अस्ति। शिक्षके विश्वासः अस्ति। अन्तिमः वाक्यः अभवत्। अस्तु, विश्वासः अस्ति। अस्तु, सम्यक्। पश्यतु, भारतदेशः महाराष्ट्रम् अरण्यं मन्दिरं देवः भक्तिः। भारतदेशः सप्तमी का भविष्यति? भारतदेशे महाराष्ट्रं सप्तमी का भविष्यति? महाराष्ट्रे अरण्यं अरण्ये मन्दिरं मन्दिरे देवः देवे भक्तिः भक्तौ। भक्तौ भक्तिः भक्तौ किञ्चित् भिन्ना भवति विभक्ति। भक्तिः भक्तौ। इदानीं संतोष महोदयतः उपरि गच्छामः। भारते महाराष्ट्रम् अस्ति। भारते महाराष्ट्रम् अस्ति। भारतं कुत्र अस्ति? भारतं महाराष्ट्रे अस्ति। भारते महाराष्ट्रम् अस्ति। भारते महाराष्ट्रम् अस्ति, सम्यक्। भारतं कुत्र अस्ति? भारतं
बालन दादा भारतम तर भारत आशिया खंड सर. खंडात सांगा ना. आशिया खंड. आशिया भारतः खंडे भारतं जम्बूद्वीपे आशिया खण्डः कुत्र अस्ति जम्बूद्वीपे अस्तु भारतम् आशिया खण्डे अस्ति भारतम् आशिया खण्डे अग्रे गच्छामः डैश अरण्यम् अस्ति महाराष्ट्रे अरण्यम अस्ति. महाराष्ट्रे अरण्यम् अस्ति अग्रे डैश मंदिरम् अस्ति अरण्ये अरण्ये तुम्हाला कळालं तर एका लाईनीत अरण्ये मंदिरम् अस्ति अरण्ये मंदिरम् अस्ति हा डैश देवः अस्ति मंदिरे मंदिरे देवः अस्ति. डैश भक्तिः अस्ति देवे भक्तिः अस्ति. भारते महाराष्ट्रम् अस्ति महाराष्ट्रे अरण्यम् अस्ति अरण्ये मंदिरम् अस्ति मंदिरे देवः अस्ति देवे भक्तिः अस्ति कः स्मरति पूर्वाणि वाक्यानि पूर्वाणि वाक्यानि न तु एतानि वाक्यानि पूर्वाणि वाक्यानि तानि वाक्यानि कः स्मरति एतानि वाक्यानि सर्वे स्मरन्ति तानि वाक्यानि वदन्तु ग्रामे विद्यालये ग्रामे विद्यालयः अस्ति विद्यालये वर्गः अस्ति आम् वर्गे शिक्षकः अस्ति आम् प्रकोष्ठे शिक्षके विश्वासः अस्ति आसन्दे प्रकोष्ठे आसन्दः आसन्दः अस्ति प्रकोष्ठे आसन्दः अस्ति आसन्दे शिक्षकः अस्ति शिक्षकः अस्ति. शिक्षकः अस्ति शिक्षके विश्वासः अस्ति एतानि वाक्यानि आम् भारतं भारतदेशे भारते महाराष्ट्रम् अस्ति आम् महाराष्ट्रे महाराष्ट्रे अरण्यम् अस्ति महाराष्ट्रे अरण्यम् अस्ति अरण्ये मन्दिरम् अस्ति अरण्ये मन्दिरम् अस्ति मन्दिरे देवः अस्ति मन्दिरे देवः अस्ति देवः देवे अस्ति. भक्तिः अस्ति देवे भक्तिः अस्ति भक्तौ मुक्तिः अस्ति मुक्तौ परिसमाप्तिः अस्ति मुक्तेः अनन्तरं किमपि नास्ति सा काष्ठा सा परागतिः तस्याः पश्चात् किमपि नास्ति पश्यन्तु इदानीं लतायां गीता गीतायां पुस्तिकायां पाठशाला पाठशालायां पश्यतु एतत् किम् अन्नम् एतत् किम् स्थालिका सीतायां स्थालिकायाम् अन्नम् अस्ति स्थालिकायाम् अन्नम् अस्ति अन्नम् अस्ति स्थालिकायाम् अन्नम् अग्रे पश्यतु कपाटिकायां वस्त्रम् अस्ति कपाटिकायाम् एतत् किम् स्यूतः एतत् किम् एतानि किम् करवस्त्राणि करवस्त्राणि एतत् किम् कर्तरी एतानि कानि कंकणानि एषा का घटी हस्तघटी एषः कः दूरवाणी जंगमवाणी चलभाषः मोबाइल एषा का शाटिका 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 पश्यतु
प्रश्नं कथं प्रष्टव्यम् इति पश्यतु। एषः कः? एषः स्यूतः। एतानि कानि? करवस्त्राणि करवस्त्राणि। एषा का? कर्तरी एषा कर्तरी एषा कर्तरी एतानि कानि? एतानि एतानि कंकणानि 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 एषा का? एषा घटी एषा घटी एषा घटी। पूर्णवाक्येन उत्तरं ददतु ददन्तु। हा, एषः कः? एषः दूरवाणी दूरवाणी एषा का? एषा शाटिका शाटिका इदानीं शाटिका। वदन्तु सन्तोष महोदय, कपाटिकायां किम् अस्ति? आम्, हा, सन्तोष महोदय। कपाटिकायां स्यूत शूत शूत अस्ति शू नाही, स्यू। स्यू हा, स्यूतः। स्यूतः अस्ति बलराम दादा, कपाटिकायां किं किम् अस्ति? कपाटिकायां करवस्त्राणि सन्ति सन्ति। किरण भगिनी, कपाटिकायां का अस्ति? कपाटिकायां कर्तरिः अस्ति। कर्तरी नदी, कर्तरी देवी अस्तु। हा, मंगल भगिनी, कपाटिकायां कानि सन्ति? कपाटिकायां करवस्त्रं सन्ति। अच्छा, करवस्त्रम्। अग्रे धनश्री भगिनी, कपाटिकायां किम् अस्ति? कपाटिकायां कंकणानि सन्ति उत्तमम्। हा, अंजलि भगिनी, कपाटिकायां का अस्ति? कपाटिकायां घटी अस्ति घटी अस्ति। कपाटिकायां दूरभाषः अस्ति। कपाटिकायां शाटिका अस्ति। एतानि सर्वाणि वस्तूनि कपाटिकायां सन्ति। पश्यतु इदानीं। अस्तु, पश्यन्तु, उत्तमम्। अस्तु, सप्तमी कक्षा। कक्षायां कक्षायां पश्यतु, कक्षायां का अस्ति? वदन्तु। कक्षायां शिक्षिका अध्यापिका अध्यापिका अस्ति अध्यापिका अस्ति। हा, क्रमेण गच्छन्तु। अंजलि महोदय अभवत्। कक्षायाम् अध्यापिका अस्ति। अग्रे कक्षायां धनश्री। कक्षायां छात्राः सन्ति उत्तमम्। अग्रे, हा, असं इति गम्मत्। हा, कक्षायां छात्रः अस्ति। मंगल भगिनी, कक्षायां पुस्तकानि सन्ति। अस्तु, अग्रे किरण भगिनी। आसन्द तथा न उत्पीठिका यत् चित्रे दृश्यते, यत् शब्दः दृश्यते तदेव वक्तव्यः। कक्षायां छात्राः अस्ति। छात्रा अस्ति, छात्राः न। स्त्रीलिंग छात्रा, पुल्लिंग छात्रः। अवगतम्? आम्। आम्। अग्रे कक्षायां पुस्तकम् अस्ति कक्षायां पुस्तकम् अस्ति। उत्तमं, क्षम्यतां। हा, अग्रे किं दृश्यते? किं शब्दं पटे दृश्यते? कक्षायां हरितफलकम् अस्ति कक्षायां हरितफलकम् अस्ति। हा, कक्षायां भित्तिपत्रम् अस्ति कक्षायां भित्तिपत्रम् अस्ति। अग्रे अंजलि भगिनी। कक्षायां पुस्तकानि सन्ति अग्रे कक्षायाम् आसन्दः अस्ति अग्रे कक्षायां
अस्ति कक्षायाम् उत्पीठिका अस्ति उत्तमम् अग्रे वीणा भगिनी कक्षायां सुधाखण्डः अस्ति सुधाखण्ड इत्युक्ते चाक् खडु खडु अग्रे पुस्तकं त्यजतु कक्षायाम् अङ्कनी अस्ति अंकनी पेन्सिल लेखनी पेन अंकनी पेन्सिल लेखनी पेन अस्तु कक्षायाम् इतो कक्षायां किम् अस्ति बालानन्द कक्षायां लेखनी अस्ति लेखनी अस्ति संतोष महोदय कक्षायाम् अवकरकण्डोलः अस्ति अवकर इत्युक्ते कचरा अवकर कंडोलः इत्युक्ते बास्केट डस्टबिन कक्षायाम् अवकर कंडोलः अस्ति कक्षायाम् इतोपि किम् अस्ति अंजलि भगिनी कक्षायां मानचित्रम् अस्ति मानचित्रम् अस्ति देशस्य चित्रम् अस्ति अग्रे कक्षायां भित्तिघटी अस्ति भित्तिघटी अस्ति अस्तु किं किं स्मरन्ति वदन्तु इदानीं कक्षायां किं किम् अस्ति किं किं स्मरन्ति शीघ्रं शीघ्रं मंगला भगिनी कक्षायां छात्राः सन्ति छात्राः सन्ति असम्यक् असाधु छात्राः सन्ति अस्तु छात्राः सन्ति अग्रे वीणा भगिनी कक्षायां कक्षायां हरितफलकम् अस्ति उत्तमम् अग्रे किरणा भगिनी कक्षायाम् उत्पीठिका अस्ति अग्रे कक्षायाम् आसन्दः अस्ति अग्रे अन्यः पुरुषः कक्षायां भित्तिघटी अस्ति कक्षायां भित्तिघटी अस्ति अग्रे कक्षायां मानचित्रम् अस्ति उत्तमं कक्षायाम् इतोपि किं किम् अस्ति कक्षायाम् अध्यापिका अस्ति अध्यापिका अस्ति अग्रे कक्षायां पुस्तकानि सन्ति अग्रे पुस्तकायां सुधाखण्डः कक्षायां सुधाखण्डः अस्ति कक्षायां सुधाखण्डः अस्ति अग्रे कक्षायाम् अङ्कनी अस्ति अंकनी अस्ति लेखनी अस्ति कक्षायाम् इतोपि किं किम् अस्ति कक्षायाम् अवरकण्डोलः अस्ति अवकरकण्डोलः अस्ति कक्षायां भित्तिघटी अस्ति भित्तिघटी अस्ति भित्तिचित्रम् अस्ति कक्षायाम् अङ्कनी अस्ति कक्षायां अंकनी लेखनी अभवत् अंकनी लेखनी अभवत् उत्तमं सर्वम् उक्तवन्तः सर्वान् शब्दान् उक्तवन्तः पश्यतु कपाटिका कपाटिकायां कक्षा सर्वे वदन्तु कक्षायां वाटिका वाटिकायां सभा सभायां मम पश्चात् वदतु शालायां पीठिकायां मम पश्चात् वदतु सभा सभायां शाला शालायां पाकशाला पाकशालायां पत्रिका पत्रिकायां माला मालायां पेटिका पेटिकायां संचिका संचिकायां संचिका इत्युक्ते फाइल संचिका माला मालायां उत्पीठिका उत्पीठिकायां दिनदर्शिका दिनदर्शिकायां शाखा शाखायां वार्ता वार्तायां परीक्षा परीक्षायां कक्षायाम् अस्तु नौका नदी कः वदिष्यति का वदिष्यति नौका नद्याम् अस्ति नौका नद्याम् अस्ति नदी नद्यां गौरी गौर्यां जननी जनन्यां देवी
देव्यां भवानी भवान्यां नौका नद्याम् अस्ति नौका नद्यां तरति वहति अस्ति भवति वस्त्राणि करवस्त्राणि द्रोणी द्रोणी द्रोण्या वदन्तु करवस्त्राणि द्रोणी वदन्तु वस्त्राणि द्रोणी अस्ति वस्त्राणि 1 2 3 4 5 6 भरपूर वस्त्राणि बहूनि सन्ति अतः वस्त्राणि द्रोण्यां सन्ति वस्त्राणि द्रोण्यां सन्ति सम्यक् वस्त्राणि द्रोण्यां नदी नद्यां जलं कूपी जलम कुप्यां कुप्यामि कुप्यां कुप्यां जलं कुप्याम् कुप्याम् अस्ति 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 की सन्ति इतोपि यद्यपि अत्र बहवः कूप्यः सन्ति तर्हि अपि एकमेव स्वीकरणीयम् बहुवचने कथं भविष्यति तत् श्वः आरभ्य पठनीयम् अस्तु जलं कूप्याम् अस्ति अस्तु अग्रे कूपी कूप्यां जलमस्ति लेखनी लेखन्यां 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 द्रोणी द्रोणं द्रोण्यां कूपी कुप्यां कूप्याम् अंगुली अङ्गुल्यां अंगुल्यां घटी कट्यां घट्यां दूरवाणी दूरवाण्यां दूरवाण्याम् एतावत् सप्तमी विभक्ति श्वः आरभ्य बहुवचनं पश्यामः तत्पश्चात् अद्य शीघ्रम् अभवत् अस्तु किञ्चित् अन्यं पश्यामः अस्तु अस्तु पश्यामि यदि मह्यं किमपि आवश्यकम् अस्ति चेत् आवश्यकम् इति वदामि आवश्यकम् यदि किञ्चित् आवश्यकं नास्ति तर्हि मास्तु इति वदामि आवश्यकम् अस्ति चेत् आवश्यक आहे आवश्यकं नास्ति चेत् मास्तु मास्तु आवश्यकं शब्दः विशेषणः अस्ति अतः कदा कदा आवश्यकः कदा कदा आवश्यकं कदा कदा आवश्यकी पुनः शृण्वन्तु आवश्यकं शब्द त्रिषु लिंगेषु चलति पुल्लिङ्गः अस्ति चेत् आवश्यकः स्त्रीलिङ्गः अस्ति चेत् आवश्यकी नपुंसकलिङ्गः अस्ति चेत् आवश्यकं पश्यतु किं किम् आवश्यकं सुखम आवश्यकं पाहिजे गरज सुखम अग्रे धनम आवश्यकम आरोग्यम् आवश्यकम् आरोग्यम आवश्यकम धनं विना आरोग्यं विना धनस्य कोऽपि लाभः नास्ति आरोग्यमस्ति चेत् धनस्य उपभोगं कर्तुं शक्यते अतः अस्माकं शास्त्रेषु उक्तम् अस्ति शरीरम् आद्यं खलु धर्म साधनम् यदि शरीरम् अस्ति तर्हि धनस्य काय म्हणताय
आरोग्यमस्ति तर्हि धनस्य उपयोगं भवति, धनमस्ति तर्हि सुखं भवति। आरोग्यम् खलु धर्मसाधनम्, आरोग्यं प्रथमम् अनन्तरं सर्वम्। किं किम् आवश्यकं? सुखम् आवश्यकं, धनम् आवश्यकम्, आरोग्यम् आवश्यकम्, अग्रे गृहम् आवश्यकम्। आवश्यकम्, गृहम् आवश्यकम्। भोजनम् आवश्यकम् आवश्यकम्। भोजने प्राणः अस्ति, अतः भोजनम् आवश्यकम्। सर्वे शब्दाः नपुंसकलिङ्गानि भवन्ति, अतः आवश्यकम् आवश्यकम् आवश्यकम्। शिक्षा आवश्यकी, नौका आवश्यकी, बुद्धिः आवश्यकी, प्रज्ञा आवश्यकी। किन्तु अत्र किं किम् आवश्यकं नपुंसकलिङ्गमेव पश्यामः। अग्रे पश्यन्तु, किं किं मास्तु, किं किं मास्तु जीवने, पश्यन्तु। औषधं मास्तु दुःखं मास्तु मास्तु, कष्टम् मास्तु कष्टं मास्तु। कष्टम् इत्युक्ते सुखेन जीवनं जीवामः, कष्टं मास्तु, सुखेन जीवामः। अग्रे कोपः उपः मास्तु। मास्तु कोपः सर्वविनाशस्य कारणः, नरकस्य द्वारम्। किन्तु किं करणीयं? कोपः विघ्नं मास्तु विघ्नं मास्तु। इतोपि किं किं मास्तु वदन्तु, वदन्तु। शत्रु किं किम् अस्ति? शत्रुः मास्तु, उत्तम। शत्रुः कोऽपि उक्तवान्, शत्रुः। धनश्री भगिनी, औषधं को औषधं मास्तु। श्लोकः आवश्यकम् आवश्यकम् आवश्यकम्। आवश्यकः, आवश्यकम् गीता आवश्यकी, आवश्यकी आवश्यकी मराठी अर्थः आवश्यक श्लोकस्य ज्ञानम् आवश्यकम् आवश्यकं शब्दस्य उपयोगः भोजने भवति। सूपः आवश्यकः, रोटिका आवश्यकी। यदा शिबिरे भवामः तदा आवश्यकम् आवश्यकी आवश्यकः अत्यन्त महत्वपूर्णाः शब्दाः। अस्तु, धनश्री भगिनी मम पश्चात् गायतु। तेषां सततयुक्तानां तेषां सततयुक्तानां तेषां सततयुक्तानां तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तम् ददामि बुद्धियोगं तं येन मामुपयान्ति ते। येन मामुपयान्ति ते तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। अस्तु, पश्यन्तु, एषः श्लोकः 10मे अध्याये भवति। अस्मिन् श्लोके भगवान् वदति, अहं कदा ज्ञानं ददामि, स्वरूपज्ञानं ददामि,
अपरिच्छिन्नं सुखं कदा ददामि भगवान् वदति। महाराष्ट्रे जगति विश्वे बहवः सम्प्रदायाः सन्ति, ते वदन्ति भजनेन किं भविष्यति। तर्हि अत्र भगवान् एव उक्तवान् तेषां सततयुक्तानां तेषां ये सततं प्रीतिपूर्वकं भजतां देवा प्रीतिपूर्वकं प्रेम्णा स्नेहेन भजन्ति। यदि अभंगम गायन्ति तर्हि स्नेहेन गायन्ति, प्रीत्या गायन्ति, न तु गानार्थं गायन्ति। प्रीत्या गायन्ति, सततयुक्तानां सततं गायन्ति। तं बुद्धियोगं ददामि। तं पुरुषं ये प्रीतिपूर्वकं भजनं गायन्ति तेभ्यः बुद्धियोगं ददामि, ज्ञानं ददामि। अतः यदा कोऽपि वदति भजनेन किं भविष्यति, ज्ञानं स्वीकरोतु, तर्हि भवान् उत्तरं ददातु यत् भगवान् एव 10मे अध्याये उक्तवान्, यदि कोऽपि भक्तः प्रीतिपूर्वकं भजति तर्हि अहं ज्ञानं ददामि। तेन ज्ञानेन किं भविष्यति, येन माम् उपयान्ति, तेन ज्ञानेन सः भक्तः मत्स्वरूपं भवति, मम भिन्नः न भवति। जीवः जीवरूपेण अवशिष्टः न भवति, एकरूपं भवति। तर्हि किं करणीयं, सदा ईश्वरस्य गानं भजनं गानीयम् अस्माभिः सततं। तर्हि भगवान् ज्ञानं ददाति, तेन ज्ञानेन सर्वदुःखानां हानिः ध्वंसः भविष्यति। अतः किं करणीयं, सदा भजने रमणीयम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। धन्यवाद आचार्य। प्रतिदिनम् एकवारं वीडियो पश्यतु।